आकीर्णे नखराजिकान्ति विभवैः उद्यत्सुधा वैभवैः आधौतेऽपि च पद्मरागलिते हंसव्रजैराश्रिते नित्यम् भक्तिवधू गणैश्चरहसि कुरु स्थित्वा मानस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनी हृदारामेघजीर्नच्चदाः स्रस्ता भक्तिलताच्चटा विलसिताः पुण्यप्रवालाश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासनाः ज्ञानानन्दसुधामरन्दलहरी संवेत्फलाभ्युन्नतिः नित्यानन्दरसालयम् सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विज सेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भुध्यानसरोवरम् व्रजमनोऽहंसावतं सस्थिरम् तिं क्षुद्राश्रयपल्वलभ्रमणा सञ्जातश्रमम् प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नुमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्छैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिरामसकृत् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनःपूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् हरिः ओम्